नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथा काव्यस्य चतुर्विंशतिकथायाः विषये आलोचनां करिष्यामः। एतस्याः चतुर्विंशतिकथायाः शीर्षकस्य नाम भवति प्रसङ्गबोधाः। अतः आगच्छन्तु विषयारम्भं कुर्मः। ग्रीक देशस्य प्रसिद्धदार्शनिकः शूकरः आसीत्। सर्वे तस्मिन् शूकरे आदरम् अकुर्वन्। स सहनशीलतायाः साक्षादेव प्रतिमूर्तिः आसीत्, किन्तु तस्य पत्नी सर्वदा कुपितैवासीत्। यदा शूकरः अध्ययनं कर्तुम् उपविशति स्म, तदा तस्य पत्नी क्रन्दन्ती उच्चैः अवोचत्, यदि शूकरस्य परिवारः न भविष्यत् तर्हि शूकरः पुस्तकं विवाहम् अकरिष्यत्। मया सह विवाहं कृत्वा मह्यं दुःखं प्रददासि इति। पत्न्याः एतादृशं वचनं श्रुत्वा शूकरः मौनमाश्रयत्। एकदा पत्नी कलशं धृत्वा जलमानेतुम् अगच्छत्। गमनात् प्राक् शूकरं प्रति अवदत्, भोः नाथ, पाकं कृतवती, भवान् खादतु। शूकरः अवदत्, देवी, त्वं जलमानयनाय गच्छ, अहं किञ्चित् विलम्बेन खादिष्यामि इति। शूकरस्य वचनं निशम्य पत्नी जलमानेतुम् अगमत्। कूपस्य निकटे अन्यस्त्रीभिः साकं स्वगृहस्य गार्हस्थ्यविषये श्रावितवती। एकघण्टायाः परं जलकलशमानीय पत्नी गृहं प्रत्यावर्त्य पतिम् अपृच्छत्, भोः भवान् भोजनम् अकरोत् न वा? शूकरः उवाच, अहं लेखनकर्मणि व्यग्रो अभवम्। अस्मात् त्वं यदेव उक्तवती तद्विषयम् अहं सम्पूर्णमेव विस्मृतवान् इति। इमं विषयं श्रुत्वा पत्नी असहमाना सती उच्चैः क्रन्दनम् अकरोत्, भोजनं वारं वारं पाकं करोमि वा? मम अन्यत् कार्यं नास्ति किम्? मां किमर्थं विवाहं कृतवान्? एतान्येव पुस्तकानि किमर्थं
विवाहं न करिष्याः इति इत्थमुक्त्वा क्रोधेन पत्युः शिरसि पूर्णजलकलशं पातितवती। एतदनन्तरं शूकरः अवदत्, देवी त्वं धन्योऽसि, त्वं पुरातनकथाप्रमाणं कृत्वा दर्शितवती। अहं श्रुतवान् यः मेघः गर्जति स न वर्षति इति, परन्तु अहमद्य पश्यामि त्वं मेघसदृशी गर्जसि, जलं च वर्षसि इति। शूकरः हसन् आसीत्, परन्तु तस्य एकः मित्रं विरक्त सन्नुवाच, इयं स्त्री दुष्टा, इयं तु भवतः योग्या नास्ति। शूकरः अवदत्, इत्थं इयं स्त्री मदर्थं योग्या अस्ति। इयं काले काले कष्टं दत्त्वा परीक्षां करोति स्म। अद्यतन परीक्षायां सा संयमतां रक्षितुं न शक्ता आसीत्। पत्नी एतच्छ्रुत्वा शूकरस्य चरणयोः पतितवती, तथा पश्चात्तापं कृत्वा विलपितवती, अहं क्षन्तव्या, भवान् देवः अस्ति, अहं भवन्तं नैव अज्ञाशिषम्। अद्य मम ज्ञानोदयः जातः इति। शिक्षा कस्मिन्नपि कर्मणि कस्मैचिदपि बाधां नोत्पादयेत्। अद्य एतावत् पर्यन्तं 24 कथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः 25 कथायाः विषये आलोचनां विधास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।